हरिः ओम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसादनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीवते धीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषत्तद्विश्वमुपजीवते अधिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाग्नेहं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्याताध्यानं नारायणः परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्धेन्तं विश्वशम्भुवम् पद्मघोषप्रतीकाशकं हृदयं चाप्यधोमुखम् अधो निश्चाविधस्त्यान्तेनाभ्यामुपरितिष्ठते कालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगं शिलाभिस्तुलम्भत्याघोषसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्थिर्विश्वतोमुखः सोऽग्रभग्वपचन् तिष्ठन्नाहारमजरः कविः तिर्यगोर्धमदश्याहीरश्मयस्तस्य सन्तता सन्थापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्धुल्लेखे भवाश्वरः एवारशूकवत्तन्भे भेदाभास्वत्यणोपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र श्रोक्षर परमेश्वराढ ऋतकं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यं उदामृतत्वस्येषानः यदन्नेनाधिरोहति एतावाणस्य महिमा अथोऽध्यायागश्च पूरुषः आदोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्वोदयेत्पुरुषः आदोऽस्येहाद्भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशनेऽभि तस्मात् विराडजायत विराजोऽधिपूरुषः स जातो अत्यरिष्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता असन्तो अस्यासीधाज्यं ग्रेष्मयद्मत्सरद्दविः सप्तास्यासन् परितयः त्रिःसप्तक्समितकृताः देवा यत्यज्ञन्तन्वानाः अबध्नन् पुरुषं पशुं कैयज्ञं बर्हिषे प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त आध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्वृतं बृहदाद्यं पशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामाणि जग्झुरे छन्दागुंसि जग्झुरे तस्माद् यजुस्तस्मात्
तस्मानजायत तस्मादश्वा अजायन्त एकेशो भयादतः गावो हजग्जुरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यततुः कदिता व्यकल्पयन् मुखं किमस्य कौ बाहु काभूरूपादा उच्छयते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरुतस्य त्वैश्चः अभ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत अघादेन्द्रस्याग्निश्च प्राणाद्वायुरजायत अभ्यामादिदन्तरिक्षं समवर्तत अभ्यां भूमिस्तोत्राद तथा लोकागुम्बकल्पयन् एदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्यतेरः नामानि कृत्वा विवधनि यदास्ते आता पुरस्ताद्गमुदाजहर चक्रप्रदध्वान् प्रतिधत्ततस्मृतः तमेवं विद्वान्नं मृतह्य भवते अन्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयदं तदेवाः आणिधर्माणि प्रथमान्यासन् हनाकं महिमानस्तिदन्त यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्भूतप्रदर्वैरथा आच्छ विश्वकर्मणः समवर्ततादि तस्य त्वष्टाभितद्रूपमेदे तत्पुरुषस्य विश्वमातारमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान्नं मृतह्य भवते अन्यः पन्था विद्यते यनाय प्रजापतिश्चर्यर्थेऽन्तः अजायमानो बहुधा विजायते तस्य देहाः परिजानन्ति योनिम् अनेर्थेनां पदमिच्छन्ति वेदसः ओ देवेभ्यः नमते ओ देवानां पुरोहितः ओ यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋषं ब्राह्मं जनयन्तः देवा अग्रे ततब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवासन्वसे श्रेष्ठते लक्ष्मेश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याख्यम् इष्टं मनिषाणाम् अमुं मनिषाणाम् सर्वं मनिषाणाम् तच्छय्योरावृणीमहे दातुं यज्ञाय दातुं यज्ञपदे भक्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ओर्धं जगातु मेढम् अन्नोऽस्मद्विपदे पञ्चपुष्पदे ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः ॐ करता दुख हरता जय जय गणराया दुख करता दुख हरता जय जय गणराया सुख करता दुख हरता जय जय गणराया प्रथम
पावन साई बाबा शिव साई बाबा योगेश्वर साई मुरारी योगेश्वर हे त्रिपुरारी नित्यानंद ब्रह्मानंद प्रेमानंद साई बाबा
विठ्ठले हरी नारायण शांति शांति समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु ॐ शान्ति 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 जय बोलो भगवान श्री सत्य साई बाबा की